हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनीं श्रियं देवीमुपमये श्रीमादेवी जुषतां कांसोस्मितां हिरण्यप्राकारां माद्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपमये श्रियम् चन्द्रां प्रभासां यशसां ज्वलन्ति श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मार्यान्तरायाश्च बाह्या अलक्ष्मी उपेतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतो सुरास्त्वस्मिन् कीर्तिं वृद्धिं ददातु मे शुद्धिपासामलचेष्टां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वाणि ऋणं मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाकरेषिणीम् ईश्वरीं सर्वभूतानां कामिहोपमये श्रियम् मनसा काममाकृतिं वाचः सत्यमसीमयि पशूनारूपमन्वस्य मयि श्रीश्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपसृजन्तु विघ्नानि चिकलिका वसवे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यवकर्णीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं दाहो दास्योऽश्वान् विन्देयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुराजमन्वहं सुक्तं पञ्चदशष्टं च श्रीरामं सततं जपेत्।